सरिता प्रधान। अहम केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे शिक्षाशास्त्री प्रथम वर्षे ख वर्गे पठामि। अद्य अहम श्री संस्कृत शिक्षण सूत्राणि विषये किंचित् वदामि। विभिन्न विषयाणाम् अध्यापने उपयुक्तानि कानिचित् मनोवैज्ञानिक शिक्षण सूत्राणि सन्ति। छात्राणाम् अवगमने रीतिं विश्लेष्य सरलतया बोधयितुम् उपयुक्तानि कानिचित् शिक्षणसूत्राणि निरूपितानि। संस्कृतशिक्षणे तेषाम् उपयोगः शिक्षण अधिगम प्रक्रियायां फलवतरः करोति। अतः तेषां विवरणम् अत्र संक्षेपणं क्रियते। प्रथमतः ज्ञातात् अज्ञातं प्रतिः, फ्रॉम नोन टू अननोन। प्रतिदिनं नवार्जितज्ञानम् अन्यस्मिन् दिने नवीनपाठ्यांशस्य कृते पूर्वज्ञानं भवति। छात्राणां पूर्वज्ञानं पूर्वानुभावश्च नूतनज्ञानप्राप्तौ पूर्वज्ञानेन सम्बन्धः विना नूतनज्ञानस्य मस्तिष्के प्रवेशः न भवति। नूतनज्ञानस्य पूर्वज्ञानेन सह सम्बन्धः कल्पनीयः। संस्कृतशिक्षणे विशेषतः व्याकरणपाठे छात्राणां पूर्वानुभवस्य आधारेण नूतनविषयाणाम् अध्ययनं सुकरं भवति। अज्ञातविषयस्य ज्ञानप्राप्तये ज्ञातविषयः सहायकः भवति। इतिहासपाठेषु प्राचीनकालिकघटनाः वर्ण्यन्ते। वर्तमानकाले छात्रैः ज्ञाताः घटनाः सन्ति। तासाम् आधारेण इतिहासस्य विषयाः बोधनीयाः। प्रस्तावनासोपाने छात्राणां पूर्वज्ञानेन साकं नूतनविषयस्य सम्बन्धं स्थापयामि। तेन अज्ञातः पूर्वज्ञानात् परं नवीनज्ञानं प्रदेयः। तस्मात् परम् आगच्छति सरलात् कठिनं प्रति, फ्रॉम सिम्पल टू कॉम्प्लेक्स। इदं सूत्रं पूर्वोक्तसूत्रेण साकं सादृश्यं भवति। ज्ञातविषयः सरलः भवति, अज्ञातविषयः कठिनं भवति। अध्यापकः सरलविषयं प्रथमं पाठयेत्, तदनन्तरं कठिनविषये प्रवेशः भवति। सरलानि लघूनि वाक्यानि पाठयेत्, तदनन्तरं कठिनवाक्यानि पाठयेत्। अलङ्कारशास्त्रे आदौ उपमालङ्कारः, तस्मात् अनन्तरं रूपकालङ्कारस्य प्रयोगः भवति। छन्दसि प्रथमतः अनुष्टुप्छन्दः भवति सरलः, तस्मात् परं कठिनः भवति उपजाति, उपेन्द्रवज्रा, मन्दाक्रान्ता, स्रग्धरा इत्यादयः। तस्मात् परं विधिः भवति स्थूलात् सूक्ष्मं प्रतिः, फ्रॉम कॉन्क्रीट टू अब्स्ट्रैक्ट। संस्कृतशिक्षणे स्थूलानि वस्तूनि इन्द्रियगोचराणि भवन्ति। स्थूलवस्तूनां ज्ञानं सुलभं भवति। वस्तूनि प्रदर्श्य तेषां नाम, स्वरूपं, स्वभावश्च क्रमशः वर्णनीयः। वर्णनात्मकनिबन्धानां बोधकात् परं भावात्मकः निबन्धः बोधनीयः। एतदर्थं चित्रं, मानचित्रं, प्रतिकृतिः, अभिनयः, उदाहरणं, प्रयोजनम् अपि करणीयः। छात्राः कदलीफलं नेत्रेण दृश्यते इति वदन्ति, तदा अध्यापकः बोधयति नेत्रेन्द्रियेण कदलीफलस्य वर्णः, आकारः गृह्यते। त्वगेन्द्रियेण तस्य मृदुत्वं, घ्राणेन्द्रियेण तस्य गन्धः, रसनेन्द्रियेण तस्य रुचिः ज्ञायते। तस्मात् परम् आगच्छति पूर्णात् अंशं प्रति, फ्रॉम होल टू पार्ट्स। छात्रः प्रथमं समग्रवस्तुं पश्यति, ततः परम् एव तस्य दृष्टिः निर्दिष्टेषु अवयवेषु गच्छति। मनोवैज्ञानिकानुसारं दृष्टिगोचरपदार्थस्य पूर्णाकृतिम् एव मनः गृह्यते। अध्यापकः छात्राणां पुरस्तात् बोधनविषयस्य पूर्णरूपेण संस्थाप्य ततः विश्लेष्य अंशानां विवरणं कुर्यात्।